नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 58तमः श्लोकः अहमत्र पठामि। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। अथ श्लोकस्य पदच्छेदः। यदा संहरते च अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। अथ श्लोकस्य अन्वयः। यदा अयं सर्वशः इन्द्रियार्थेभ्यः कूर्मः अङ्गानि इव इन्द्रियाणि संहरते च तदा तस्य प्रज्ञा प्रतिष्ठिता। अनन्तरं श्लोकस्य सारांशश्च। येन प्रकारेण कूर्मः स्वशरीरं सर्वशः स्वकोशेषु निलीयते तेन प्रकारेण विषयेभ्यः स्वेन्द्रियाणां संहरणं कुर्वतः ज्ञानं स्थिरं भवतीति अस्य श्लोकस्य आशयः। धन्यवादः।